नमस्कारः सुप्रभातम्। अद्यतनवार्ताः। अमेरिकादेशे भारतीयानां संख्या वर्धमाना अस्ति। अमेरिकादेशे भारतीयानां संख्या वर्धमाना अस्ति। 2020-2000तमे वर्षे प्रायः 67,000 भारतीयाः नागरिकतां प्राप्तवन्तः। भारतम् अमेरिकादेशं प्रति नूतननागरिकाणां द्वितीयं बृहत्तमं धारा अभवत्। प्रथमं मेक्सिकोदेशः अस्ति, तथैव फिलिपीन् देशः तृतीयस्थाने अस्ति, क्यूबा देशः चतुर्थे, डोमिनिक गणराज्यं पञ्चमस्थाने च अस्ति। अमेरिकी प्रकृतिकरण नीति प्रतिवेदने एतत् प्रकाशितम् अस्ति। उद्योग भ्रष्टाचारे उच्चन्यायालयस्य निर्णयः। पश्चिमबङ्गस्य शिवाङ्गनगरे सर्वकारीय शिक्षकाणां नियुक्तिप्रक्रियायाम् अनियमिततायाः प्रकरणे राज्यस्य उच्चन्यायालयेन प्रमुखः निर्णयः दत्तः। ह्यः न्यायालयेन उपयुक्तं श्रुत्वा 16+2000तमस्य वर्षस्य उद्योगपरिषदः सम्पूर्णतया निरस्तं कृतम्। फलतः 24,000 जनानाम् उद्योगानि निरस्तीकृतानि सन्ति। अमित शाह सनपुरं किमर्थं चिनोति स्म? केन्द्रीय गृहमन्त्री अमित शाह 15 दिनाङ्के रविवासरे ओडिशानगरम् आगच्छति। अतः अमित शाह सनपुरतः स्वस्य अभियानस्य आरम्भं किमर्थं करिष्यति? भाजपा तटदक्षिण उत्तरयोः स्थाने पश्चिम ओडिशानगरं किमर्थं चयनं कृतवान्? पश्चिमे ओडिशा देशे भाजपा पक्षस्य प्रदर्शनं सुष्ठु वर्तते इति कथ्यते। 29+2000तमे वर्षे 5 लोकसभा सदस्याः अपि भाजपा दलस्य कृते विजयम् अभवत्। अमेरिका भारतं CAA विषये ज्ञानं ददाति। अमेरिकी संसदस्य विशेष संशोधन समित्याः प्रतिवेदने उक्तं यत् अस्मिन् वर्षे भारते कार्यान्वितः नागरिकता संशोधन अधिनियम भारतीय संविधानस्य केषाञ्चन खण्डानाम् उल्लङ्घनं कर्तुं शक्नोति। भारतस्य 55+19तमे वर्षे निर्मितस्य नागरिकता अधिनियमस्य संशोधनं कृत्वा अस्मिन् वर्षे मार्च मासे CAA अधिनियमस्य कार्यान्वयनम् अभवत्। न्यायालयेन केजरीवालस्य उपरि 75,000 रूप्यकाणां दण्डः कृतः। दिल्ली उच्चन्यायालयेन जनहित याचिकायां निरस्तं कृतम्, यस्मिन् अरविन्द केजरीवालस्य सर्वेषु अपराधिकप्रकरणेषु जामीनः प्राप्तः। न्यायालयेन न केवलं जनहितजागृतिः निरस्तं कृतः, अपि तु याचिकाकर्तायाः उपरि 75,000 रूप्यकाणां दण्डः अपि कृतः। अवकाशकाले बालकानां कृते अवकाशशिक्षणम्। राज्यसर्वकारेण तीव्रतापस्य कारणेन ग्रीष्मकालस्य प्रारम्भे अवकाशस्य घोषणा कृता अस्ति, येन अस्मिन् अवकाशे बालानाम् अध्ययने न बाधितं भवति। तस्मात् बालानां विरामः दीयते। ग्रीष्मकालीन अवकाशेषु अवकाशवर्गाः प्रदत्ताः भविष्यन्ति। अस्य कृते विशेष पाठ्यक्रमः निर्मितः भविष्यति। वर्गानुसारं छात्रैः सह व्हाट्सएप इत्यत्र समूहः भविष्यति। अस्माभिः भारतीयैः सह कार्यं कर्तव्यम्। पाकिस्तान विशेषज्ञः। भारतस्य अर्थव्यवस्थायाः विषये बहवः समाचाराः प्राप्ताः, येषु भारतम् एकस्मिन् दिने विश्वस्य तृतीया बृहत्तमा अर्थव्यवस्था भविष्यति इति पूर्वानुमानं कृतम् अस्ति। परन्तु भारतं तृतीयं बृहत्तमम् अर्थव्यवस्थां भविष्यति इति विभिन्नैः प्रतिवेदनैः पूर्वानुमानं कृतम् अस्ति। अन्ताराष्ट्रिय मुद्राकोषेन अपि भारतस्य अर्थव्यवस्थायाः पूर्वानुमानं कृतम् अस्ति। उत्तरकोरिया देशेन बैलिस्टिक क्षेपणास्त्रं प्रहारितम्। दक्षिणकोरिया देशस्य पूर्वतटे उत्तरकोरिया देशस्य क्षेपणास्त्रम् आक्रमणस्य अनन्तरं जापानदेशे उच्चसचेतनतायाः सूचना अस्ति। एप्रिल मासस्य 22 दिनाङ्के सोमवासरे जापानदेशस्य तटरक्षकदलेन सचेतनतायै सूचितः। उत्तरकोरिया देशेन परमाणुशक्तियुक्तं क्षेपणास्त्रं पातितम् इति सूचना दत्ता। NHK न्यूज इत्यनेन जापानस्य अनन्य आर्थिकक्षेत्रस्य बहिः उत्तरकोरिया देशस्य क्षेपणास्त्रं प्रक्षिप्तम् इति वृत्तान्तः। इति वार्ताः। धन्यवादः। जयतु भारतं, जयतु संस्कृतम्।